अथ सप्तदशोऽध्यायः मैत्रेय उवाच नशम्यात्मभुवा गीतं कारणं शङ्कयोज्जिताः ततः सर्वे न्यवर्तन्त त्रिदिवाय दिवौकसः दितेस्तु भर्तुरादेशात् अपत्यपरे शङ्किनी पूर्णे वर्षस्यते साध्वी पुत्रो प्रसोषुवे यमो उत्पाता बहवस्तत्र निपेतुर्जायमानयोः देवे भुव्यन्तरिक्षे च लोकस्योरुभयावहाः सहाचला भुवश्चेलोर्दिश सर्वा प्रज्वलुः सोल्काश्चाशनयस्पेतुः केतवश्चार्तिहेतवः ववो वयो सुदुःस्पर्शः भूत्काराणीरयन्मुहुः उन्मूलयन्न गपथेन्वात्याणि कोरजोध्वजः उद्धसत्तडीदम्भोदघटया नष्टभागने व्योम्नि प्रविष्टतमसा नस्मव्यादृश्यते पदम् चक्रोशविमनावार्धेर् उधूर्मीक्षुभीतोदरः सोदपाणाश्च सरितचुक्षुभो शुष्कपङ्कजाः मुहुः परेधयो भुवन् सराह्वो शशिसूर्ययोः निर्घाता रथनिर्ह्रादा विवरेभ्यः प्रजज्ञिरे अन्तर्ग्रामेषु मुखतो वमन्त्यो वह्ने मुल्बणम् सृगालोलुक्कटङ्कारैः प्रणे दुरशिवं शिवाः सङ्गीतवद्रोदनवधुन्नमम् सङ्गीतवद्रोदनवधुन्नमय्य शिरोदराम् सङ्गीतवद्रोदनवधुन्नमय्य शिरोधराम् व्यमुञ्चन् विविधा वाचो ग्रामसिंहास्ततस्ततः खराश्च कर्कशैक्षत्तः कुरैर्घ्नन्तो धरातलम् खार्खाररभसामत्ताः पर्यधावन्वरुत्तशः रुदन्तरासभत्रस्ता नीडादुदपतन्खगाः घोषेरण्ये च पशवः शक्रुन्मूत्रमकुर्वत गावोत् सन्नसृग्धोहास्तो यथा पूर्यवर्षिणः व्यरोदन्देवलिङ्गाणि द्रुमापेतुर्विनानिलम् ग्रहान् पुण्यतमानन्य भगनांश्चापि दीपिताः अतिचेरोर्वक् क्रगत्या युयुधुश्च परस्परम् दृष्ट्वाण्यांश्च महोत्पातान तत्तत्त्वविदप्रजाः ब्रह्मपुत्रानृते भीता मेनिरे विश्वसंप्लवम् तावादिदैत्यो सहसा व्यज्यमानात्मपौरुषो वभृधातेष्मसारेण कायेनाद्रिपतीव
दिवे स्पृशो हेम किरीटकोटिभिर् निरुद्धकाष्ठौ स्फुरदङ्गदा भुजौ गां कम्पयन्तौ चरणै पदे पदे कट्यासुकाञ्चार्कमतीत्यतस्ततुः प्रजापतिर्नाम तयोरकार्षीत् यप्राक्स्वदेहात्यमयोरजायत तं वै हिरण्यकशिपुं विदुःप्रजा यं तं हिरण्याक्षमसोतसाग्रतः चक्रे हिरण्यकशिपोर्दोर्भ्यां ब्रह्मवरेण च अशे सपालान् लोकां स्त्रीन् अकुतो मृत्योरुद्धतः हिरण्याक्षोऽनुजस्तस्य प्रियप्रीतिक्रुदन्वहम् गदापाणिर्दिवं यातो युयुत्सोर्मृगयन्रणं तं वीक्ष्य दुःसहजवं रणत्काञ्चन नूपुरं वैजयन्त्यास्रजायुष्टम् असंयस्तमहागदम् वैजयन्त्यास्रजाजुष्टम् अंसंयस्तमहागदम् मनोवीर्यवरोत्सिक्तमसृण्यमकुतोभयम् भीतानिलील्यरे देवास्ताक्ष्यस्त्रस्ता इवाहयः स वै तिरोहितान् दृष्ट्वा महसा स्वेन दैत्यराट् सेन्द्रान् देवगणान् क्षीबान् अपश्यन् व्यनदद्भृशम् ततो निवृत्त क्रीडिष्यन् गम्भीरं भीमनिस्वनम् विजगाहे महासत्त्व वर्धिं मत्त इव द्विपः तस्मिन् प्रविष्टे वरुणस्य सैनिका यादो गणासन्नधियः स साध्वसाः अहन्यमाना अपि तस्य वर्चसा प्रदर्शिता दूरत्तरं प्रदोद्रुः सवर्षपोगानो ददो महाबलश्चरण्महोर्मीश्वसनेरितान्मुहुः मौर्व्याभिजग्ने गदया विभावरीम् आसेदिवांस्तात् पुरीं प्रचेतसः तत्रोपलभ्यासुरलोकपालकम् यादोगणानामृषभं प्रचेतसं स्मयन् प्रलब्धुं प्रणिपत्य नीचव जगादमे देह्यधीराजसंयुगम् तं लोकपालोऽधिपतिर्बृहच्रवा वीर्यापहो दुर्मदवीरमाणिनां विजित्य लोके किल दैत्यदानवान् यद्राजसूयेन पुरा यजत्प्रभो स एव मुत्सिक्तमदेन विद्विषा दृढं प्रलब्धो भगवानपाम्पतिः रोषं समुत्थं शमयन् स्वया धिया व्यो व्यवोचदद्घोङ्पशमं गता वयम् पश्यामि नान्यं पुरुषात्पुरातनात् यः संयुगे त्वां रणमार्गकोविदम् आराधयिष्यत्
यसोरर्षभेहितम् मनस्विनोयं गृणते भवदृशाः तं वीरमाराधभि पद्य विस्मयः शयिष्यसे वीरशयेष्वभिर्वृतः यस्त्वद्विधानामसतां प्रशान्तये रूपाणि धत्ते सदनुग्रहेच्छया इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षदिग्विजये सप्तदशोऽध्यायः